केतु कवचम्। ॐ अस्य श्री केतु कवच स्तोत्र महामन्त्रस्य त्र्यंबक ऋषिः, अनुष्टुप् छन्दः, केतुर्देवता, कं बीजं, नमः शक्तिः, केतुरीति कीलकम्, केतुकृतपीडा निवारणार्थे, सर्वरोगनिवारणार्थे, सर्वशत्रुविनाशार्थे, सर्वकार्यसिद्ध्यर्थे, केतुप्रसादसिद्ध्यर्थे जपे विनियोगः। श्रीगणेशाय नमः। केतुं करालवन्दनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं। चित्रवर्णः शिरः पातु, भालं धूम्रसमुद्यतिः पातु नेत्रे पिङ्गलाक्षः, श्रुति में रक्तलोचनः। घ्राण पातु स्वर्ण भस्मीबुकं, सिंहिकासुतं पातु कण्ठं च मे केतुः, स्कन्धो पातु ग्रहादि, हस्तो पातु सुरश्रेष्ठः, कुक्षिं पातु महाग्रह, सिंहासनः कटी पातु, मध्यं पातु महासुरः, उरु पातु महाशीर्षो, जानुनी मेतिकोपनः पातु पादौ च मे कुरः, सर्वाङ्ग नरपिङ्गलः। य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी भवेत्। इति श्री ब्रह्मांड पुराणे केतु कवचं संपूर्णम्।